उच्चदेवतायु सुस्थानं गच्छ। ॐ पुण्याहं पुण्याहं पुण्याहम् एवमस्तु गोब्राह्मणेभ्यो शुभं भवन्तु, राघवं धनं शान्तिं भवन्तु, इष्टोदय कुलदेवतां शुभं भवन्तु, शुभं भवन्तु, शुभानि भवन्तु। ॐ सर्वेषां स्वस्ति भवन्तु, सर्वेषां पुण्यं भवतु, सर्वेषां शान्तिः भवतु, सर्वेषां मङ्गलं भवतु, भवान् मङ्गलं भवतु, परमात्मा भवतु, आयुष्मान् भव, दीर्घजीवी दीर्घायु भव, कल्याणं अग्निदायु स्वस्थानु गच्छ। गणनारायणं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं गमननयनं योगिविद्यानगम्यं वन्दे विष्णुभयभयहरं सर्वलोकैकनाथं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। देवकी सुत गोविन्द वासुदेव। ସ୍ୱାଟର। ତଳେ ବାଜି ନେଇଥିଲା। ଗୋଟେ ଜରି ଆଣିଥିଲା। ତୁ ସେଇଠି ମୁଁ ଦେଖୁଛୁ, ଏଇ ନିଆଁରେ ଦେଖା ତ। सत्यनारायणाय संस्कृतानैवेदं समिच्छापानयतनाय सुमनायतनाय पञ्चभानाय धानसि सन्तुष्टमन्तो भवते पुष्पाञ्जलि। भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। त्वमेव परमेश्वरः, त्वमेव परमात्मा च सर्वात्मने नमो नमः। भूः स्वतस्यैतुवैनं भर्गोदेवस्य धीमहि धियो यो न प्रचोदयात्। भूः स्वः तस्य पितृवरेण्यं भर्गोदेवस्य धीमहि धियो यो न प्रचोदयात्। भूः स्वः तस्य पितृवरेण्यं भर्गोदेवस्य धीमहि धियो यो न प्रचोदयात्। पञ्चदेवता पुंसामुखे भगवान् नमः। पुष्पाणि समर्पयामि। गणपत्यादि पञ्चदेवताभ्यो एषः यथास्थाने यथाभागम् एषोऽमृतः नैवेद्यं स्वाहा। तानाय पुनाय सुगुणजनाय पञ्चबाणाय मुदधानसि सन्तुष्टवर्धो भवास्ते पुष्पाञ्जलि गृहीत्वाहा। ॐ गजाननभूत। देख रहे हैं लश्करी सॉन्ग। विदर्भव ପଞ୍ଚାମୃତ କରିଦ। ଅରେ ପଞ୍ଚାମୃତ ଭାଇ, କହିଲୁ ପଞ୍ଚାମୃତ। ଯା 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 ଯା, କହିବୁ ଭାଇ, କହ। ମାଇଁ, ପଞ୍ଚାମୃତ କରୁଛ ମାଇଁ? ହଁ।